दुर्गाय नमः। ओं छातवेदसे सुनवामसो ममरादीदो निदः दिवेदः सनःपर्षरति दुर्गान् विश्वानावेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णान्तमसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गान् विश्वाः पूश्च पूर्वे बहुलान पूर्वे भवातोकायतनया यशम्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावा अतिदुरितादिवर्षे अग्ने अत्रिवन्मनसा गृणानोः अस्माकं भोज्यविता तनूनाः पृतनाजितकुं सहमानमुग्रमग्निकुं भुवेम परमाच्छतस्तात् सनःपर्षरति दुर्गान् विश्वाक्षामद्देवो अतिदुरिताद्यग्निः प्रत्योषकमेढ्यो अध्वरेश सनाच्च होतानव्यश्च सश्चे स्वाञ्चाः अग्ने तनुवं पिप्रयस्मास्मभ्यञ्च सौभगमाय जश्वा गोभिर्जिष्टमयि जोनिषिक्तं तवेहेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमपि सम्वसानो वैष्णवीं लोकह्यमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। श्री दुर्गा परमेश्वरी देवताभ्यो नमः। आवाहयामि ध्यायामि आवाहयामि स्थापयामि पूजयामि।